ಎಲ್ಲರಿಗೂ ನಮಸ್ತೆ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹ ಕರಾವಲಂಬ ಸ್ತೋತ್ರ ಕನ್ನಡದಲ್ಲಿ ಓದಿ ಜೀವನದಲ್ಲಿ ಯಶಸ್ಸು ಶತ್ರುನಾಶ ಸಮೃದ್ಧಿಗಾಗಿ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹನ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುವುದು ಅತ್ಯಂತ ಶ್ರೇಯಸ್ಕರವಾಗಿದೆ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹನ ಕರಾವಲಂಬ ಸ್ತೋತ್ರ ಕನ್ನಡದಲ್ಲಿ ಇಲ್ಲಿದೆ ತಪ್ಪದೇ ಇದನ್ನು ಓದಿ ಇದರಿಂದ ಜೀವನದಲ್ಲಿ ಸಕಾರಾತ್ಮಕ ಫಲಗಳು ಕಾಣುವಿವೆ ಶ್ರೀ योनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगमणेरं जितपुण्यं मूर्ते योगीशशाश्वतशरण्यभवाब्धिपोत लक्ष्मीनरसिंहमा देहिकरावलम्बिं ब्रह्मेन्द्ररुद्रमरुदर्क किरीटकोटि कमलामल कमलामलकान्तिकात लक्ष्मीक सत्कु

लक्ष्मीनरसिंहदेहि करावलम्बं संसारजालपति तस्य जगन्निवास सर्वेन्द्रियार्थवडिशार्थजोषोपमस्य प्रोत्कम्पितप्रचु कमस्तकस्य लक्ष्मीनरसिंहमदेहि करावलम्बं संसारकोपमतिघोरमगाधमूलम् सम्ताप्य दुःखशतसर्प समाकुलस्य दीनस्य देवकृप यापातमागतस्य लक्ष्मीनरसिंहदे करावलम्बं संसारभीकरेन्द्रं कराभिघात निषिभ्यमानवपुषं सकलार्तिनाश प्राणप्रयाण समाकुलस्य,

आ रुह्युकं परिणम पद तु लक्ष्मी नरसिंह मदिई करवलम् संसार सागरम विशाल कराकला नत्र ग्रह सित निग्रह निग्रहस्य वैत्रस्य रम्भ पीडितस्य लक्ष्मी करावलम् సంసార సాగర నిమజ్జన మోహం మానం దీనం విలోకయ విభో కరుణాని దేమా ప్రహలాద కేదరి పరిహార పరాతార లక్ష్మి నరసింహమదేవి కరాలలంబం సంసార భోగ दुःखितस्य आत्मस्य च वलिदागः दुहितस्य लक्ष्मी नरसिंहा मदेही करावलम्बम बद्वोदये वटा बहुतर जयन्तम् एकात्मनवरं चकितं दयालु लक्ष्मी नरसिंहा

मन्यनसिंदु तनयाम् मवलं यत्ष्टन। रामेतरेन वरतावय पर्मचिन्धं। लक्ष्मीन रसिंहम देहिकरावलंबं। अन्दस्यमे पुप्त विमेकर महातन्यस्या। चोड़ि महावली वये निस्य लक्ष्मीनरसिंहमदे करावलम्बं प्रह्लादनाद पराशरपुरपुन्दरीक व्यासादिभागवतपुरपुन्द भूनिमास भक्तानुगुप्तपरिबालक लक्ष्मीनरसिंहमदे करावलम्बं लक्ष्मीनरसिंहचरणाच मधुव्रतेन पटन्ति लक्ष्मीनरसिंहणां च मधुव्रतेन स्तोत्रं कृतं शुभकरं भुविशङ्करेण ते जीवने यशस्सु समृद्धिकालि तत्पदे स्तोत्रबहुरे